कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। प्रियाः सुरभारती समुपासकाः श्रोतारः, संस्कृतसाप्ताहिक्याः अङ्केऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। श्रव्यपत्रिकायाः अङ्कमेतम् आदाय उपस्थितः अस्मि अहं दिव्यानन्द झाः। अयि सुधियाः श्रोतारः, आरम्भे शृणुमस्तावत् सुभाषितमेकम्, तच्च मधुरेण स्वरेण प्रस्तौति अस्माकं सहयोगी जतिन शर्मा। शान्तितुल्यं तपो नास्ति, तोषान्न परमं सुखं, नास्ति तृष्णा परो व्याधिर्न च धर्मोदया परः। शांति जैसी कोई तपस्या नहीं है, संतोष जैसा कोई सुख नहीं, कामना जैसी कोई व्याधि नहीं है और दया जैसा कोई धर्म नहीं। प्रियाः श्रोतारः, सम्प्रति सरामः प्रसंग प्रभागं प्रति, यत्र अद्य नीतिपरक पद्यानि प्रस्तौति मम सहयोगिनी सुषमा कुमारी। अयि जागरूकाः श्रोतारः, जागतिक घटनाः ज्ञातुं सम्प्रति चलामः वार्ता प्रभागं प्रति। अद्य साप्ताहिक वैश्विक वार्ताः प्रस्तौति ऋचा झा। रक्षा मंत्री राजनाथ सिंहः देशस्य रक्षोत्पादने निजीक्षेत्रस्य वर्धमानां सहभागितां प्रकाशयन् अवदत् यत् भारतस्य रक्षानिर्यातः अधुना 23 कोटिरूप्यकाणि अभवत्। मन्त्रिमण्डलेन अष्टमस्य केन्द्रीय वेतनायोगस्य सन्दर्भनियमाः अनुमोदिताः। राष्ट्रपतिः द्रौपदी मुर्मुः अन्ताराष्ट्रिय सौर संघटनस्य सभायाः अष्टमं सत्रम् उद्घाटितवती। वातावरण परिवर्तनस्य सम्भावनानां निवारणाय त्वरितस्य दृढस्य च उपायानाम् आवश्यकतायां बलं प्रदत्तवती। प्रधानमन्त्री नरेन्द्र मोदी मुम्बई नगरे समुद्यनेतॄणां सम्मेलनं सम्बोधितवान्। उक्तवान् च यत् वैश्विक संघर्षस्य मध्ये भारतं शान्तेः, समावेशी विकासस्य च प्रतीकरूपेण वर्तते इति। बिहार विधानसभा निर्वाचनस्य प्रथमचरणस्य मतदानाय विविध राजनीतिदलानि प्रचारकार्ये संलग्नानि सन्ति। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य एकतानगरे सहस्रैककोटिरूप्यकाधिकानां विकासपरियोजनानां शुभारम्भं कृतवान्। गृहमन्त्रिणा अमितशाहेन उद्घोषितं यत् एक भारत इत्येतस्य प्रतीकरूपेण भव्य एकता पथसञ्चलनं प्रत्येकस्मिन् वर्षे अक्टोबर मासस्य 31 दिनाङ्के एकतानगरे आयोजितं भविष्यति इति। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे सहायकाचार्याः वेद विभाग समन्वयकाश्च डॉक्टर सुधाकर कुमार पाण्डेय महाभागाः। सम्प्रति अस्मदीय सहयोगिना पुनीत त्रिपाठिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉक्टर पाण्डेय वराणां विचारान्। नमो नमः प्रियाः श्रोतारः, भवद्भिः श्रूयते संस्कृत साप्ताहिक्याः विशेष परिचर्चा। अद्य अस्माभिः साकं केन्द्रीय संस्कृत विश्वविद्यालयः जयपुर परिसरस्य वेद विभागे सहायकाचार्यः समन्वयकः च डॉक्टर सुधाकर कुमार पाण्डेय महोदयः। अद्यतनीयस्य ज्ञानविज्ञान प्रभागस्य चर्चायाः विषयो विद्यते सद्यैव गतः छठ महापर्व उत्सवः। आगच्छन्तु जानीमः यत् अस्य उत्सवस्य किं वैशिष्ट्यं, कथमाचर्यते इत्यादयाः विषयाः। महोदयः,
स्वागतमस्ति भवताम् अस्मिन् साक्षात्कार प्रभागे। धन्यवादः पुनीत त्रिपाठी महोदयः। महोदयः, अस्माकं श्रोतृजनेभ्यः विस्तरेण प्रतिपादयन्तु अस्य महापर्वस्य विषये। अनुष्ठानं किं किं भवति, व्रत केन प्रकारेण भवति इति अयं विषयः वर्तते। छठ पर्वस्य अनुष्ठानं चतुर्दिनात्मकं भवति। प्रथमः नहाय खाय प्रथमदिनं वर्तते। अस्मिन् दिने व्रतारम्भः भवति। जनाः स्नानं कृत्वा शुद्ध व्रतं स्वीकुर्वन्ति। केवलम् एकवारं भोजनं गृहीत्वा शुचिर्भवति। द्वितीयदिनं खरना भवति। व्रती आदिवसम् उपवासं कृत्वा सायंकाले सूर्याय खीर गुण आदिभिः नैवेद्यं दत्त्वा व्रतम् आरभ्यते। तृतीय दिवसे संध्या अर्घदानं तृतीय दिवसे भवति। अस्ताचल गते सूर्ये नदी तीरे वा सरसि वा दीप प्रज्वाल्य अर्घ्यं दीयते। दीपैः जलविहारः भवति। वातावरणम् अतीव मनोहरं भवति। चतुर्थ दिवसे प्रातः अर्घ्यदानं भवति। प्रातः काले उदयमान सूर्याय अर्घ्यं समर्प्य व्रत समापनं क्रियते। अनेन कृतेन सूर्यः प्रसन्नः भवति। आयुः आरोग्यम् ऐश्वर्यं च ददाति। इदानीम् अहं छठ पर्वस्य महत्त्वम् इति विषयम् अधिकृत्य काचित् वक्तुम् इच्छामि। भारते धर्मसंस्कृतिः अतीव प्राचीनमस्ति। अस्मिन् धर्मपरम्परायां नानापर्वणि जनजीवनस्य अविभाज्य भागाः सन्ति। पर्वाणि केवलम् आनन्दोत्सवाः न अपितु लोकहिताय आत्मशुद्धये च साधनानि भवन्ति। एतेषु पर्वेषु छठ पर्वः अत्यन्तं पावनः तेजोमयः च अस्ति। अस्य पर्वस्य उपास्य देवता सूर्यदेवः तथा षष्ठी देवी स्तः। सूर्यः विश्वस्य जीवनी शक्तिः, प्रकाशस्य मूलम्, आरोग्यस्य कारणं च अस्ति। अतः अस्य आराधना मानवजीवनं सुसम्पन्नं करोति। छठ पर्वस्य उत्पत्तिः विषयं किं वर्तते, अर्थात् छठ पर्वस्य उत्पत्तिः का कथा अस्ति, अस्मिन् विषये अपि बहु रोचकं वर्तते। प्राचीनपुराणेषु तथा वेदेषु सूर्योपासना विशेषेण वर्णिता अस्ति। ऋग्वेदे उच्यते सप्ताश्वा रथमारुह्य विश्वं व्यचरत् रविः। ऋग्वेदे उक्तं वर्णितं वर्तते। सूर्यदेवः सप्ताश्वरथेन जगद्व्याप्य सर्वं जीवनं ददाति। छठ पर्वस्य सम्बन्धः षष्ठी देवी इत्यस्यां देव्या सह अस्ति। सा देवी कार्तिकशुक्लषष्ठ्यां प्रादुर्भूता इति पुराणेषु प्रसिद्धम्। सा बालसंरक्षणी, पुत्रप्रदायिनी, आरोग्यप्रदायिनी च। अतः अस्मिन् दिने स्त्रियः स्वसुतस्य दीर्घायुषं कामयन्त्यः व्रतं कुर्वन्ति। इतिहासे अपि उच्यते त्रेतायां रामचन्द्रेण लङ्का विजयानन्तरं सीतायाः सह अयोध्यायाम् आगत्य एषः व्रतः कृतः। पुराणेषु वर्ण्यते कदाचित् पृथिव्यां राज्ञः प्रियव्रतः नाम राजा महान् राजा आसन्। सः पुत्रकामनया बहूनि यज्ञकर्माणि कृतवान्, तथापि पुत्रं न लब्धवान्। तदा कश्यप मुनिना तस्मै सूर्यषष्ठीव्रतस्य विधिनां कथितं। तेन राज्ञां श्रद्धया व्रतं कृतं। ततः सः दिव्यतेजस्विना पुत्रेण सम्पन्नः। एवं तस्मात् कालात् एतत् व्रतं लोकप्रसिद्धं जातम्। एवं च षष्ठी तिथिः सूर्यपूजनाय विशेषफलप्रदा इति स्मृतौ निर्दिष्टम्। एतस्मिन् दिने प्रातःकाले नद्यां वा शुद्धजले स्नानं कृत्वा सूर्यदेवाय अर्घ्यं दत्त्वा सङ्कल्पं क्रियते। देशकालौ संकृत्य मम सकुटुम्बस्य सपरिवारस्य सकलमनोकामना संसिद्ध्यर्थम् आयुःकर्तारं, क्षेमकर्तारं, पुष्टिकर्तारं, तुष्टिकर्तारम् इत्यादि सर्वपापक्षयपूर्वकम् आरोग्य दीर्घायुः आयुष्य लाभार्थं सूर्यषष्ठी व्रतं करिष्ये इति संकल्पं कृत्वा तदनन्तरं पूजाविधानं क्रियते। सुवर्णरूपेण वा ताम्रपात्रेण सूर्यप्रतिमा स्थाप्य पुष्पैः, चन्दनेन, धूपदीपैः, नैवेद्यैः च यथोपलब्धसामग्रीभिः सम्पूजयेत्।
तथा च गायत्री मंत्रम, आदित्य हृदय स्तोत्रम, सूर्याष्टकम वा पठेत्। दिवसे निराहारः स्यात्। सायं सूर्यास्तकाले अर्घ्यं पुनः दत्त्वा ब्राह्मण भोजनं दक्षिणादानं च कृत्वा स्वयं फलाहारं गृह्णीयात्। व्रतस्य फलवर्णनम्। व्रतस्य छठ पर्व व्रतस्य किं फलं वर्तते? इदानीम् एतत् व्रतं सर्वपापहरं, रोगनाशकं, दीर्घायुष्करं च। व्रतस्य फलानि पुराणेषु स्मृतिषु च विस्तृतानि सन्ति। ब्रह्मवैवर्त पुराणे उक्तं यत् यः सूर्यं पूजयेत् षष्ठ्यां सन्तानार्थं विशेषतः स पुत्रवान् भवेद्, नूनं दीर्घायुः सौख्यसम्पदः। भविष्य पुराणे लिखितं वर्तते, सूर्यपूजाम् अनुष्ठाय यः षष्ठ्यां नियतः नरः तस्य देहे न रोगोऽस्ति, दीर्घं जीवति मानवः। एवं च स्त्रियः अपि एतद् व्रतं कृत्वा सौभाग्यं, पुत्रसौख्यम्, आरोग्यं च प्राप्नुवन्ति इति। व्रतं केवलं देहशुद्धये न, किन्तु मनःशुद्धये अपि कारणम्। छठ पर्वस्य आध्यात्मिक महत्त्वं किं वर्तते? छठ पर्वस्य आध्यात्मिक महत्त्वम् अत्यन्तं गूढं भवति। सूर्यः आत्मप्रकाशस्य प्रतीकः, देहस्य जीवनदायकः च वर्तते। यजुर्वेदे उच्यते सूर्य आत्मा जगतस्तस्थूकश्च। वेदान्तदृष्ट्या सूर्यः आत्मनो अभिव्यक्तिरूपः वर्तते। यथा सूर्यः बाह्यतमसः नाशकः, तथा आत्मसूर्यः अन्तःकरणतमसः नाशकः। सूर्योपासना आत्मबोधाय मार्गदर्शिका वर्तते। योगशास्त्रे अपि सूर्यनमस्कारः त्रिकालं करणीयः इति निर्दिष्टम्। एतेन देह लघुत्वं प्राप्नोति, प्राणशक्तिः सन्तुल्यते, मनः प्रसन्नं भवति। एवं सूर्यपूजनं शरीरमनसा सम्यक् सन्तुलनं स्थापयति। सूर्योपासना देहस्य रुधिरसञ्चारं सुदृढं करोति, मनः शुद्धिं च ददाति। उपवासेन इन्द्रियनिग्रहः साध्यते, संयमवृत्तिः दृढा भवति। सूर्यस्य प्रकाशः त्वचा, नेत्रः, मनः च स्वास्थ्यं ददाति। एषः वैज्ञानिकः पक्षः अपि अस्ति। सूर्योपासना आध्यात्मिक दृष्ट्या सूर्यदेवः आत्मप्रकाशस्य प्रतीकः वर्तते। वैज्ञानिक परिप्रेक्ष्ये सूर्यव्रतस्य उपयोगो महती वर्तते। आधुनिक वैज्ञानिकाः अपि वदन्ति सूर्यकिरणानि शरीरस्य स्वास्थ्यरक्षणाय आवश्यकानि वर्तन्ते। सूर्यप्रकाशात् शरीरं विटामिन् डी तत्त्वं लभते, येन अस्थयः दृढा भवन्ति। प्रातःकालीनं सूर्यस्नानं मानसिक शान्तिं ददाति, रक्तसञ्चारं सुधारयति। अतः सूर्योपासना केवलं श्रद्धासम्बन्धा न, किन्तु आरोग्योपयोगिनी अपि भवति। भारतीय संस्कृतेः वैज्ञानिकमूलम् अत्र द्रष्टव्यम्। ऋषयः प्रकृतिसंयोगेन जीवनस्य समरसत्वं यथावत् ज्ञातवन्तः। सूर्यव्रतं तस्मादेव जीवने प्राणशक्तेः संवर्धनाय साधनं वर्तते। भवते प्रकल्पिताय बहुमूल्य समयाय धन्यवादः पाण्डेय महोदयः। भवते पुनीत्रिपाठी वर्याय समस्ताय आकाशवाणी दलाय च ममापि सन्तु धन्यवादाः। नमो नमः। जयतु संस्कृतं, जयतु भारतं, वन्दे मातरम्। नमो नमः। आचार्याणां डॉक्टर सुधाकर कुमार पाण्डेय महाभागानां वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीया सहयोगिनी मुदिता वेतालः। शुक्रवासरे अक्टोबर मासस्य अन्तिमे दिने केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे एकदिवसीया राष्ट्रिया संगोष्ठी आयोजिता। अस्यां संगोष्ठ्यां राष्ट्रभाषा संस्कृतमिति विषये विद्वद्भिः परिचर्चा कृता। गुरुवासरे अक्टोबर मासस्य 30 दिने केन्द्रीय संस्कृत विश्वविद्यालयस्य पुरी स्थिते श्री सदाशिव परिसरे भारत सर्वकारस्य शिक्षा मंत्रालयस्य भारतीय ज्ञान परंपरा विभागेन
प्रत्यभिज्ञातस्य भारतीय ज्ञान परंपरा अनुसंधान केन्द्रस्य उद्घाटनं विहितम्। अत्रावसरे भारतीयं संज्ञानात्मकं विज्ञानं वाक्य परंपरा चेति विषये एक दिवसीय राष्ट्रीय संगोष्ठी अपि आयोजिता। हरियाणा केन्द्रीय विश्वविद्यालयस्य महेन्द्रगढ़ स्थिते स्वामी दयानंद सरस्वती पीठे 7 दिवसीया राष्ट्रिया कार्यशाला आयोजिता। संस्कृत व्याकरण शास्त्रे कारक प्रकरणम् इति विषयमधिकृत्य आयोजिता कार्यशाला मंगलवासरे पूर्तिं गता। अयि रसिकाः श्रोतारः, जानीमो वयं यत् बालाः कथासु गीतेषु च भवन्ति कियन्तः रुचिमन्तः। तर्हि आगच्छन्तु एहि शृणुमः बालमनोवल्लरी प्रभागे एकां रुचिकरां कथाम्। ताञ्च रुचिकरशैल्या प्रस्तौति साधना शर्मा। बालः अद्य देवोत्थान एकादशी वर्तते। अस्याः इदानीम् अहं कथां श्रावयामि। आषाढ शुक्ल पक्षस्य एकादशीतः कार्तिक शुक्ल एकादशीं यावत् दिव्यं चातुर्मास्यं भवति। तदा श्री विष्णुः क्षीरसागरे योगनिद्रां प्रविशति। बलिर्नाम असुरराजः यज्ञं कृत्वा त्रैलोक्यमपि विजितवान्। तं निगृहीतुं भगवान् श्री वामनरूपेण आगत्य त्रिपदभूमिं याचितवान्। एकेन पादेन पृथ्वीं, द्वितीयेन दिवं व्याप्तवान्। तृतीयं पादं बलिः स्वशिरसि दत्तवान्। प्रसन्नः विष्णुः पातालं तस्मै दत्त्वा स्वयम् अपि तेन सह चातुर्मासं यावत् स्थितवान्। श्रीलक्ष्मीः पातालं गत्वा बलिं भ्रातृरूपेण पतिं याचितवान्। बालाः कार्तिक शुक्ल एकादश्याम् एव बलिः भगिन्यै लक्ष्म्यै वरं दत्तवान्। तस्मात् एषा तिथिः देवोत्थान एकादशी इति रूपेण प्रसिद्धा। श्री विष्णोर्जागरणदिवसः, धर्मस्य जागरणदिवसः, भक्तेः प्रारम्भस्य च समयः। अहो, नितरां रुचिकरा ज्ञानवर्धनी च कथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगी ललित मोहन तिवारी प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिंदी पंजाबी भाषात्रय संगमम्। प्रथमं वाक्यमस्ति, सिख जनानां प्रथम गुरोः गुरु नानक देवः आसीत्। सिखों के पहले गुरु गुरु नानक देव जी थे। पंजाबी भाषा में सिक्खां दे पहले गुरु श्री गुरु नानक देव जी हैं। द्वितीयं वाक्यमस्ति, एतस्य जन्म पंजाब प्रान्तस्य तलवंडी नाम के ग्रामे कार्तिक मासस्य पूर्णिमायां तिथौ अभवत्। इनका जन्म पंजाब प्रांत के तलवंडी नामक गांव में कार्तिक मास की पूर्णिमा तिथि को हुआ था। पंजाबी भाषा में इन्हां दा जन्म पंजाब प्रांत दे तलवंडी पिंड विच कार्तिक माह दी पूर्णमासी नूं होया सी। तृतीयं वाक्यमस्ति, प्रत्येकं वर्षे जनाः अस्मिन् दिने गुरुद्वारेषु गत्वा प्रार्थनां कुर्वन्ति। हर वर्ष लोग इस दिन गुरुद्वारों में जाकर अरदास करते हैं। पंजाबी भाषा में हर साल इस दिन लोग गुरुद्वारे जाकर अरदास करते हैं। चतुर्थं वाक्यमस्ति, अस्मिन् दिवसे गुरुद्वारेषु लंगर कीर्तनयोः विशेषम् आयोजनं भवति। इस दिन गुरुद्वारों में लंगर और कीर्तन का विशेष आयोजन होता है। पंजाबी भाषा में इस दिन गुरुद्वारे विच विशेष आयोजन कीते जांदे हंते लंगर भी वर्ताया जांदा है। प्रियाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्ना। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।